श्रीसूर्य अष्टोत्तरशतनामस्तोत्रम् अरुणाय शरण्याय करुणारससिन्धवे असमानबलायार्त रक्षकाय नमो नमः आदित्यायादिभूताय अखिलागमवेदिने अच्युतायाखिलज्ञाय अनन्ताय नमो नमः इनाय विश्वरूपाय इज्ञाय भानवे इन्दिरामन्दिराप्ताय वन्दनीयाय ते नमः ईशाय सुप्रसन्नाय सुशीलाय सुवर्चसे वसुप्रदाय वसवे वासुदेवाय ते नमः उज्ज्वलायोग्ररूपाय ऊर्ध्वगाय विवस्वते उद्यत्किरणजालाय हृषीकेशाय ते नमः ऊर्जस्वलाय वीराय निर्जराय जयाय च ऊरुद्वयाभावरूपयुक्तसारथये नमः ऋषिवन्द्याय ऋग्रन्थे ऋक्षचक्रचराय च ऋजुस्वभावचित्ताय ्यस्तुत्याय ते नमः रूकारमातृकावर्ण रूपायोज्ज्वलतेजसे रूक्षाभिनातमित्राय पुष्कराक्षाय ते नमः लुप्तदन्ताय शान्ताय कान्तिदाय घनाय च कनत्कनकभूषाय खद्योताय नमो नमः लूनिताखिलदैत्याय सत्यानन्दस्वरूपिणे अपवर्गप्रदायार्तशरण्याय नमो नमः एकाकिने भगवते सृष्टिस्थित्यन्तकारिणे गुणात्मने घृणिभृते बृहते ब्रह्मणे नमः ऐश्वर्यदाय शर्वाय हरिदश्वाय शौरये दशदिक्सम्प्रकाशाय भक्तवक्ष्याय ते नमः ओजस्कराय जयिने जगदानन्दहेतवे जन्ममृत्युजराव्याधिवर्जिताय नमो नमः औच्छस्थानसमारूढरतस्थायासुरारये कमनीयकरायाब्ज वल्लभाय नमो नमः हन्तर्ब्रहिप्रकाशाय अञ्चित्यायात्मरूपिणे अच्युतायामरेशाय परस्मै ज्योतिषे नमः अहस्कराय रवये हरये परमात्मने तरुणाय वरेण्याय ग्रहाणाम् पतये नमः ॐ नमो भास्करायादिमध्यान्तरहिताय च सौख्यप्रदाय सकलजगतां पतये नमः नमः सूर्याय कवये नमो नारायणाय च नमो नमः परेशाय तेजोरूपाय ते, ते नमः ॐ श्रीहिरण्यगर्भाय ॐ श्रीं सम्पत्कराय च ॐ ऐं इष्टार्तदायानुप्रसन्नाय नमो नमः श्रीमते श्रेयसे भक्तकोटिसौख्यप्रदायिने निखिलागमवेद्याय नित्यानन्दाय ते नमः इत्यथर्वणरहस्ये श्रीसूर्य अष्टोत्तरशतनामस्तोत्रम्